अर्जुन उवाच सन्न्यासं कर्मणां कृष्णा पुनर्योगं च संसदि यस्यैतयोरेकं तन्मे ब्रूहि सुनिश्चितम् श्रीभगवानुवाच सन्न्यासं कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिच्यते ज्ञेयः स नित्यसन्न्यासी यो न वेत्ति न कङ्क्षति निर्द्वन्द्वो हि महाभावो सुखं बन्धात् प्रमुच्यते साङ्ख्ययोगौ पृथग्बाला प्रवदन्ति न पण्डिताः एकं यक्षाङ्के प्राप्यते स्थानं तद्योगैरपि गम्यते एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति सन्न्यासस्तु महाभावो दुःखमाप्तुमयो गतः योगयुक्तो मुनिर्ब्रह्माणचिरेणाधिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रिया सर्वभूतात्मा भूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् दर्शन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् शृण्वन् तुमिन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्ते इति धारयन् ब्रह्मणाध्याय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्बसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिना कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये युक्तकर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् आयुक्ता कामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यस्यते सुखं वशी भवद्वारे पुरे देहि नैव कुर्वन्न कारयम् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते नादत्ते कस्यचित् पापं न चैवासुकृतं विभुः अज्ञानेनावृतं ज्ञानं तेषां ज्ञानेन तु तज्ज्ञानं येषां नाशितमात्मनः शेषामादित्यज्ञानं प्रकाशयति तत्परं तद्बुद्धयस्तदात्माना तन्निशितपरायणा गच्छन्त पुनरावृत्तिं च अनुद्धूतकल्मषाः विद्याविनयसम्पन्ने ब्राह्मणे कविहस्तिनि श्रुतिनिधयो च पाठे च पण्डिता समदर्शिनः इह युवते तत्सर्वो येषां श्यामेत्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ये स्थिताः न प्रणश्येत्प्रियं प्राप्य नो विद्येत्प्राप्यताप्रियं स्थिरबुद्धिसम्मूढो ब्रह्मविद् ब्रह्मणि स्थितः कार्यस्पर्शेषु सकर्ता विद्यतन्तात्मनिः स ब्रह्मयोगयुक्ताता सुखमक्षयमश्नुते ये हि संस्पर्शजा योगा दुःखयोनय एव ते आद्यमनुच कौन्तेया न तेषु रमते बुधः शक्नोति हैव यः सोढुं प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं स युक्ता सुखिना नरः योगसंसोतरा रामादानज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणमचयाक्षीणकल्मषाः छिन्नद्वैतयतात्माना सर्वभूतहिते रताः कामक्रोधवियुक्तानां विलीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणं वस्तुयोगितसाम्नां सत्यां गत्वा परिपालयन् चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समो कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियमनोबुद्धिं मुनिर्मोक्षपरायणः विगतेच्छाय भयक्रोधो यसादा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां च प्रतिगच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम 5मोऽध्यायः।